नमः शिवाय रुद्राक्षमाला शिवकृपाय देवप्रभा रुद्राक्षं धारयामि सदा शिवस्मरणे तन्मय अहम् गङ्गाजलं यत्र तिष्ठते रुद्राक्षत् तत्र वर्धते महादेवस्य कृपया पापन्नश्यते तत्क्षणान्ते एकवक्त्रं चतुराक्षं पञ्चवक्त्रं शरक्षकम् सप्ताष्टनवद्वार्ध शर्हम् सर्वं सिद्ध्यन् प्रयच्छति शिवोत्थानं रुद्राक्षेण मुक्तिं ददाति निश्चितं भक्त्या धारयते यस्ये सर्वं सिद्ध्यन् दर्शके मुङ्गाक्षरे शिवरूपं हि धारये सततं नरो शिवनामसहस्रे पूजयेद्या समुक्तिफला